ॐ मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र गतपाठः पञ्चमः पाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे तत्र वयं सर्वादौ इज्ञणः सम्प्रसारणम् इति सूत्रं पठितवन्तः। अस्य सूत्रस्य आवश्यकता तत्र पृष्ठौहः अर्थात् पृष्ठवाह इति योऽयं शब्दः तस्य शब्दस्य तत्र द्वितीया विभक्तेः बहुवचनस्य रूपस्य साधनाय आपतिता। यणः स्थाने प्रयुज्यमानः यः इक् सः सम्प्रसारणसंज्ञः स्यात्। ततः स्वाह ऊठ् इति सम्प्रसारणविधायकं सूत्रम् अस्माभिः पठितम्। तत्र भस्य वाहः सम्प्रसारणम् ऊठ् स्यात् इति अस्माभिः तस्य अर्थः दृष्टः। यद्यपि वकारस्य सम्प्रसारणवर्णः उकारः भवति, ह्रस्वः उकारः भवति इति इज्ञणः सम्प्रसारणम् इत्यनेन एव सूच्यते। तथापि दीर्घः ऊकारः अत्र अपेक्षितः इति कृत्वा तत्र ऊठ् इत्येव सम्प्रसारणत्वेन विधीयते। तत्र विश्व ऊठ् विश्व ऊह् इत्यवस्थायाम् एते धत्यूठ्सु इत्यपि प्रयोजनं भवति। किञ्च अत्र कृतस्य ऊठग्रहणस्य अन्यानि अपि बहूनि प्रयोजनानि सन्ति। एतेन ऊठग्रहणेन अन्यदपि बहु किमपि ज्ञापकं नाम किमपि ज्ञाप्यते, तत्तु अनुपदमेव पठिष्यते। परन्तु गतपाठे अस्माभिः तावत् एते धत्यूठ्सु इत्यस्य प्रवृत्त्यर्थं तत्र ऊठ् सम्प्रसारणत्वेन विहितं, येन पृष्ठौहः इत्यादीनि रूपाणि सिद्ध्येयुः इति पठितम्। ततः ऊढ इति सम्प्रसारणानन्तरं तत्र सम्प्रसारणाच्च इति सूत्रमपि पठितं। सम्प्रसारणात् अचि पूर्वरूपमेकादेशः स्यात् इति तस्य अर्थः दृष्टः। ततः विश्वौहः इति रूपं साधितं। ततः छन्दसि एव णिः नाम विश्ववाह इति यः शब्दः णिप्रत्यये सति साधितः, स तु प्रत्ययः छन्दस्येव नाम वेदे एव भवति, लोके तु प्रयोक्तुं न शक्यते इति केचन कथयन्ति। तथा चेत् व्याख्यात्रा ग्रन्थकारेण उक्तम्, अस्तु णिप्रत्ययं न स्वीकुर्मः तर्हि अत्र णिजन्तात् विचं कुर्मः। णिजन्तात् विच् प्रत्ययं तत्र अन्येभ्योपदृश्यते इत्यनेन कृत्वा रूपम् इदं साधयामः। परन्तु तत्रापि स्थानिवद्भावेन णिचः व्यवधानात् वाह ऊठ् इत्यस्य प्रवृत्तिर्न स्यात्। अतः क्विप् अत्र एव युज्यते। ततः तत्र उक्तं कौलुप्तं न स्थानिवत् इति स्थानिवद्भावाभावात्
णिचः अव्यवधानात् वाह ऊठ् इति सम्प्रसारणं निर्बाधं भवति। अतः पृष्ठौहः इति रूपं साधयितुं शक्यते, क्लेशो नास्ति। इति व्याख्यातुः अभिमतम् अस्माभिः पठितम्। ततः गतपाठस्य अन्ते व्याख्यायाः इमाः पङ्क्तयः अस्माभिः दृष्टाः। अतएव विभाषापूर्वाण्ः पराणाभ्याम् इति सूत्रे पृष्ठौहः आगतं। पृष्ठौहः इति तत्र पञ्चमी विभक्तिः भवति। कथयति पृष्ठवाड्रूप्यम् इति लौकिकविग्रहवाक्ये पृष्ठौहः इति प्रयोगः सङ्गच्छते। लौकिकविग्रहवाक्ये तथा आश्रयः कृतः वर्तते, अतः लोकेऽपि प्रयुज्यते अयं प्रयोगः। अतः साधनीयः तु अस्ति कथञ्चित्, क्विपा वा साधनीयः। ततः अनन्तरं क्वचित् पुस्तके छन्दस्येव णिः इति प्रामाणिकाः इति पठ्यते। कव्यपुरीष इत्याद्युत्तरसूत्रे तदनुवृत्तेरावश्यकत्वात् इति तदाशयः इति एतावान् विशेषः अस्माभिः तत्र पठितः। ततः अयं च पञ्चमः पाठः हलन्तपुल्लिङ्गप्रकरणस्य प्रवृत्तः। अधुना तावत् षष्ठः पाठः हलन्तपुल्लिङ्गप्रकरणस्य अस्य तत्र भवति आरब्धः। तत्र कथयति अनः शकटं वहति इत्यर्थे। अनः अनसि अनांसि इति तत्र अनस् शब्दस्य अर्थं कथयन् नाम शकटं नाम तदेव शक्नोति वोढुं भारम् एतादृशं काष्ठेन निर्मितं लघुयानकविशेषम् अथवा यानविशेषं यस्य च कर्षणं वृषभाभ्यां कार्यते। गृहे लघूनां वस्तूनां च तत्र नयनम् आनयनम् अथवा अधिकानां वस्तूनाम् आपणादिषु भारवहनायापि तस्य प्रयोगः क्रियते। तदुच्यते अनः। नपुंसकलिङ्गे अनः अनसि अनांसि अनस् इति शब्दः तत्र भवति। कथयति इत्यर्थे अनसि वहेः अर्थात् अनसि उपपदे सति वहेः वह इति धातुः यः वर्तते तस्मात् अनसोडश्च इति क्विप्। एवं खलु नाम अनस् वह इत्यस्मात् क्विप्। समीचीनम्। अयं कृत् प्रत्ययः एव। कृत् प्रत्ययश्च कर्तरि भवति, कर्मणि अपि भवति, भावे अपि भवति। परन्तु तद्विषये वयम् अग्रे कृत् प्रकरणे पठिष्यामः विस्तरेण। अग्रे कथयति सम्प्रसारणाच्च इति पूर्वरूपम्। नैव अहं तु अग्रिमां पङ्क्तिं प्रविष्टः। तत्रैव किं कथयति क्विप् तदनन्तरं सस्य डश्च। अनस् इत्यस्य यः सकारः वर्तते तस्य सकारस्य डत्वम् अपि भवति। अनसोडश्च इति औणादिकं सूत्रम् अथवा वार्तिकं भवितुम् अर्हति, द्रष्टव्यम्।
का स्थितिः जाता। अनड् वः क्विप्। सम्यक्। अग्रे कथयति वचिष्वपि यजादीनां किति इति यजादित्वात् वकारस्य सम्प्रसारणम् उकारः। सम्यक्। विश्ववाह इत्यत्र तु वाह ऊट् इत्यनेन ऊट् सम्प्रसारणं कृतं। प्रकृते तु तस्य प्रवृत्तिः न भवितुमर्हति, यतः प्रकृते वाह इति नास्ति, प्रकृते वः इत्येव अस्ति इति भेदः। एवं खलु। अतः तत्र वचिष्वपि यजादीनां किति इति अन्यत् एकं सूत्रं वर्तते, अस्माभिः सम्प्रसारणप्रकरणे एव अग्रे पठिष्यते। तेन सूत्रेण अत्र सम्प्रसारणं विधीयते। कथयति यजादित्वात् वकारस्य सम्प्रसारणम् उकारः। अतः अनड् उः क्विप्। क्विपः तु सर्वलोपः भवति, वयं जानीमः। वकारोऽपि न तिष्ठति वेरपृक्तस्य इत्यनेन अपृक्तस्य वकारस्य एव लोपत्वात्। ततः कथयति सम्प्रसारणाच्च इति पूर्वरूपम्। एवं किल। सम्प्रसारणात् परं का स्थितिः जाता? अनड् व उ स व उ अ ह। एवं खलु। तर्हि उ अ अनयोः सम्प्रसारणाच्च इत्यनेन पूर्वरूपं भवति अनड् वु नैव अनड् उ ह अनडुः इति रूपं। तदेव कथयन्नस्ति अनडुः इति रूपं व्याख्याता। समीचीनं। कथयति ततः सुबुत्पत्तिः। अनडुः सु तस्य स इति अवशिष्यते इति स्थिते, नाम अनडुः स् इति स्थिते तत्र अस्माभिः रूपं साधनीयं वर्तते अनड्वान् इति। एवं किल। तत्र तस्य रूपस्य साधनाय तत्र कश्चन आगमः अपेक्षितः। सः आगमः इदानीम् अग्रे उच्यमानः वर्तते। अनड्वान् अनड्वानौ अनड्वान् अनड्वाहौ अनड्वानः इत्यादीनि रूपाणि अस्माभिः साधनीयानि वर्तन्ते। वयम् एतावता अनडुः आम् क्षन्तव्यः अनडुः स् इत्यस्यां स्थितौ प्राप्ताः स्मः। समीचीनं। ततः सूत्रमारभ्यते। सूत्रं वर्तते चतुरनुडुः रामुदात्तः इति। सम्यक्। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। चतुरनुडुहोः इति एकं पदं वर्तते, षष्ठीविभक्तेः द्विवचनान्तं वर्तते। आम् इति प्रथमान्तं वर्तते, उदात्तः इत्यपि च प्रथमान्तं वर्तते। तत्र चतुश्च अनडुः च चतुरनडुहौ एवं रीत्या इतरेतरयोगद्वन्द्वः स्वीकार्यः। तयोः चतुरनुडुहोः षष्ठीविभक्तिः अस्ति इत्युक्तमेव आम् इति द्वितीयं पदं भवति, प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। ततः उदात्तः उदात्तः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनं। ततः प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यं। व्याख्याता कथयति
इतोत् सर्वनामस्थाने इत्यतः सर्वनामस्थाने इत्यनुवृत्तेरिति भावः। अस्मात् सर्वनामस्थाने इत्यस्य अनुवर्तनं भवति इति। अग्रे कथयति मकारः आमि मकारः इत् आमि परतः यः मकारः वर्तते तस्य इत् संज्ञा भवति इति। एवं किल मित्वात् अन्त्यात् अचः परः अर्थात् मिदचोऽन्त्यात् परः इति परिभाषा अत्र उपतिष्ठते। कथयति उकारस्य यण् वकारः इति। अस्तु ततः पूर्वं प्रकृते इदानीम् आमागमं कुर्मः। सूत्रार्थः दृष्टः खलु। अनयोः आम् स्यात् सर्वनामस्थाने परे वा न वा। अनयोः नाम कयोः चतुर् इति यः शब्दः वर्तते संख्यावाचकः नित्यबहुवचनान्तः रेफान्तः तस्य अनडुः इति च यः शब्दः वर्तते तस्य आम् इति आगमः भवति स च उदात्तः भवति परन्तु कदा यदा सर्वनामस्थानसंज्ञकः प्रत्ययः परतः भवति तदा। सुडनपुंसकस्य इति नियमेन वयं जानीमः यत् प्रकृते सु औजस् अम् औट् एते पञ्चप्रत्ययाः सर्वनामस्थानसंज्ञकाः वर्तन्ते। समीचीनं। तर्हि अनड्डुः इत्यत्र अन्त्यः यः अच् वर्तते डकारात् परतः उकारः तस्मात् परतः आगत्य तस्य एव अवयवत्वेन तिष्ठति अयं मित् आकारः। अस्य आ एव अवशिष्यते इत्युक्तमेव। तर्हि का स्थितिः जायते अनडु आ ह सम्यक्। ततः तत्र अग्रे अन द्वाह तदेव कथयन्नस्ति उकारस्य यण वकारः नाम आकारः परतः लभ्यते अतः अत्र यः उकारः वर्तते तस्य यणं भवति वकारः आगच्छति। अनडुव् आह अनड्वाह स इति स्थितिः अनड्वाह स इति स्थितिः अस्माकं सविधे लभ्यते। एवं किल। ततः अग्रे कथयन्नस्ति नाम अन्यदपि विधानमत्र उच्यमानं वर्तते। किमुच्यते सूत्रमस्ति सावनडुहः तत्र अष्टाध्याय्याः क्रमे इदं सूत्रं पूर्वं भवति। चतुरनडोः रामदात्तः इति तु परतः भवति। तथापि सपादसप्ताध्याय्यामेव द्वे अपि सूत्रे इमे वर्तेते। समीचीनं। तर्हि तत्र तन्नाम अस्य सूत्रस्य प्रकृते कथनस्य अपेक्षा का तद् युगपदमेव स्पष्टीभविष्यति। सद्यः तावत् वयम् एतत् सूत्रं पठामः। अनड्वाः स इति स्थितिः वर्तते। ततः उच्यते किं सौ अनडुहः इति। सौ इति सप्तम्यन्तं पदं भवति। सु इत्यस्य सप्तमी विभक्तेः एकवचनान्तं पदं भवति। अनडुहः इति तत्र षष्ठीविभक्त्यन्तं पदं भवति। षष्ठीविभक्तेः एकवचनान्तं इदं पदं भवति। प्रकृते आच्छीनद्योर्नुमित्यतः नुमित्यनुवर्तते इति कथयिष्यते अग्रे। कथयति व्याख्याता अस्येति मूले उक्तं खलु अस्य नुं स्यात् सौ परे। अस्य नाम कस्य अनडुह शब्दस्य
इत्यर्थः। नाम अनडुः शब्दः यः वर्तते तस्य शब्दस्य नुं भवति कदा, यदा सुप्रत्ययः परतः भवति तदा। अग्रे कथयति व्याख्याता, नुं स्यात् इति कथयति। आच्छीनत्योर्नुम् इत्यतः नुमित्यनुवृत्तेरिति भावः। एवं खलु। अत्र मोतिलाल् बनारसिदास् इति पुस्तके आच्छीनत्योर्नुम् इति मध्ये रेखाविन्यासेन तत् कर्तितं वर्तते, कट् कृतं वर्तते, परन्तु तत् न युज्यते, तत् सम्यक् एव अस्ति, शुद्धमेव वर्तते। तत्र दोषः यः कोऽपि नास्ति। आच्छीनत्योर्नुम् इत्यतः एव अत्र नुमः अनुवर्तनं भवति। तदर्थं भवन्तः इतोपि अधिकस्पष्टतायै अष्टाध्याय्यामपि द्रष्टुं शक्नुवन्ति। अत्र प्रायः अनवधानात् एवं रीत्या मध्ये निषेधपरकं रेखा विन्यासं कश्चन कृतवान्, तद् उत्तरोत्तरटङ्कण तत्र उत्तरोत्तरपुस्तकेषु तथैव तद् मुद्रणम् अभूत् भवतु। यदि भवतां सविधे आच्छीनत्योर्नुम् इति पाठः अस्ति, शुद्धः अस्ति, तर्हि तु तत्र क्लेशः नास्ति। पुस्तकान्तरे अस्तु कथयति, इत्यतः नुमित्यनुवृत्तेरिति भावः। नाम ततः नुम् इति अनुवर्तते अतः। अग्रे कथयति, नुमि मकारः इति उकारः उच्चारणार्थः। सम्यक्। तर्हि किम् अवशिष्यते? न इत्येव खलु अवशिष्यते। अग्रे कथयति, मित्वात् अन्त्यात् अचः परः। अयमपि मित् वर्तते, यथा आम् मित् वर्तते, अतः अन्त्यः यः अच् तस्मात् परतः आगत्य अयं तिष्ठति इति। तर्हि कस्यां स्थितौ अस्माभिः अयं नुम् आरब्धः? अनड्वाः स् इति स्थितिः पूर्वम् उक्ता आसीत् खलु व्याख्यात्रा। अनड्वाः स इति स्थिते तत्र कथयति, नुमागमात् परं स्थितिं दर्शयति। अनड्वा नः स इति स्थितम्। अन्त्यः अच्कः आ इति अस्ति, तस्मात् परतः आगत्य अयं नुम् तिष्ठति, नुमः न इति तिष्ठति, अतः अनड्वा न स। समीचीनम्। ततः अग्रे एषा स्थितिः जाता। अग्रे किं क्रियते तद् नाम कश्चन अत्र विशेषः सिद्धान्तः उच्यमानः वर्तते, तं वयं पश्यामः। किमुच्यते? आदौ पूर्वपक्षः उपस्थाप्यमानः वर्तते। ननु आम् नुमौ एतौ मित्वात् अन्त्यादचः उकारात् परौ प्राप्तौ। एवं खलु। नाम तत्र अनडुः स इत्यवस्थायामेव वयं च जानीमः यत् अनडुः स इत्यत्र एव उभयोः कृते अपि सर्वाणि निमित्तानि लभ्यमानानि वर्तन्ते। आमे अपि नुमे अपि। आम् प्रत्ययायापि नुम् प्रत्ययायापि अत्र निमित्तानि सन्ति। तर्हि तदेव कथयति, मित्वात् अन्त्यात् अचः उकारात् परौ प्राप्तौ। नाम अनडुः स् इत्यवस्थायामेव आमपि प्राप्तः, नुमपि प्राप्तः। अपि च वयं जानीमः चतुरनुडोः रामदात्तः इति सप्तमाध्यायस्य प्रथमपादस्य 98तमं सूत्रं वर्तते। सामनडुहः इति च 92तमं सूत्रं वर्तते। पूर्वशास्त्रं सावनडुहः, परशास्त्रं चतुरनडोः रामदात्तः इति भवति। तथापि पश्यन्तु अग्रे विचारः श्रोतव्यः। कथयति, तत्र चतुरनुडुः इत्यां सर्वनामस्थाननिमित्तकः सामान्यविहितः। नाम सर्वनामस्थानं
प्रत्ययः परतः भवेत् इति नोक्तं। यत् किं नाम सर्वनामस्थानप्रत्ययेष्वपि कः प्रत्ययः परतः भवेत् इति तु नोक्तं, परन्तु सामान्यतया तस्य विधानं कृतम्। अग्रे कथयति, सावनडुहः इति नुं तु सर्वनामस्थानविशेषे सौ विहितत्वात् विशेषविहितः। एवं खलु, तत्र तु उक्तं नाम सर्वनामस्थानप्रत्ययेष्वपि यः सुप्रत्ययः भवति सः सुप्रत्ययः एव परतः अपेक्षितः। यद्यपि सर्वनामस्थानसंज्ञकं मह्यं ददातु इति नोक्तं, मह्यं तु कथञ्चित् परतः सुप्रत्ययः अपेक्षितः वर्तते इत्येतावदेव उक्तम्। परन्तु विशेषविधानम् अत्र वर्तते। चतुरनुडोः रामदात्तः इत्यनेन तु उक्तं सर्वनामस्थानप्रत्ययः सर्वनामस्थानसंज्ञकः प्रत्ययः यः कोऽपि परतः भवतु, सामान्येन उक्तं। परन्तु अत्र तु विशेषेण सुप्रत्ययः एव परतः अपेक्षितः इत्युक्तम्। सौविहितत्वात् विशेषविहितः कथयति, स च निरवकाशत्वात् सामान्यविहितम् आमं बाधेत। नाम तस्य क्वापि अवकाशः न स्यात्, अतः सः आदौ आमं प्रबाध्य प्रवर्तेत। एवं किल। अपि च इत्थमपि अत्र वक्तुं शक्यते इति अहं चिन्तयामि। यद्यपि अग्रे विचारः पठनीयाः एव सन्ति। कृते आमि अकृते च आमि नुं तु प्रवर्तते एव, अतः नुं नित्यः वर्तते। अतः परापेक्षयापि नाम आमापेक्षयापि अस्य नुमः प्रवृत्तिः स्यात्। आमं प्रबाध्य नुम् अत्र प्रवर्तेत। कुतः? नित्यत्वात्। वानवा। अतः आमेव बाधितः स्यात्, तत्र नुम् एव तिष्ठेत्। आम् कृते तु नुमि, तत्र पुनः आम् भवेत् वा न वा इति चिन्तनीयं वर्तते। नाम यः प्रकारः मया उच्यमानः वर्तते। यतः कृते नुमि सत्यपि यदागमन्यायं पुरस्कृत्य यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते। नुम् अस्य अनडुह इत्यस्य एव तत्र अवयवः भवति। तस्य एव अवयवः यदि अस्ति तर्हि परतः सर्वनामस्थानसंज्ञके प्रत्यये पुनः अनडुन अह इत्यवस्थायाम् अनडुह इत्यत्र अन्त्यस्य अचः परतः आगत्य आं स्थातुं शक्नुयात् खलु। अतः एषः विचारः यद् मम बुद्धौ आगतः सः चिन्तनीयः, सः युज्यते वा न वा इति द्रष्टव्यम्। अस्तु, अत्रैव सद्यः भवामः। व्याख्याता यथा कथयन्नस्ति तथा अग्रे गच्छामः। एषः तु कथयन्नस्ति नाम अमः तु सौ परतः एव अवकाशः वर्तते। आमः तु सर्वनामस्थानसंज्ञके परतः अवकाशः वर्तते। अतः विशेषविहितत्वात् निरवकाशत्वात् च नाम अन्यत्र सुप्रत्ययपरकत्वात् अन्यत्र अस्य अवकाशः एव नास्ति इति कृत्वा सामान्यविहितम् आमं बाधेत्। नाम सामान्यतया विहितः यः आम् वर्तते तस्य अयम् अपवादत्वेन तिष्ठेत्, तस्य बाधनं कुर्यात्। एवं खलु। कथयति, सोः अन्यत्र आम् विधेः चरितार्थत्वात्। आम् विधिः तु सोः अन्यत्रापि प्रवर्तते, सौ परतः एव प्रवर्तेत इति नास्ति। तत्र तु सर्वनामस्थानसंज्ञकाः प्रत्ययाः अन्येपि बहवः सन्ति, तेषु परेषु प्रवृत्तिः भविष्यत्येव तस्य। एवं खलु। कथयति, तथा च अनडुन् इति स्यात्, अनड्वान् इति न स्यात्। यदि आडागमः क्षन्तव्यः आमागमः एव न जातः तर्हि अनडुन् इति अनिष्टं
प्रयोगं वयं प्राप्स्यामः अग्रे प्रथमायाः विभक्तेः एकवचने। परन्तु अपेक्षितं रूपं वर्तते तत्र अनड्वान् इति। अनड्वान् इत्यस्य तु यदि रूपस्य अस्माभिः सिद्धिः कर्तव्या तर्हि तु तत्र नूनमेव अस्माभिः आमागमः कर्तव्यः एव स्यात्। अग्रे कथयति, एकां समस्याम् एताम् उक्तवान्, अपि च कथयति नाम एतत् सन्दर्भे एव कथयति, किञ्च सम्बुद्धौ हे अनडुः सम्बुद्धेः विषयः उच्यते इति स्थिते सम्बुद्धौ इति अग्रे सूत्रम् अस्माभिः पठिष्यते अचिरेण। चतुर्णोः स्यात् सम्बुद्धौ इति उच्यते। तच्च सूत्रम् अत्र एव पादे 99तमं सूत्रं वर्तते। अर्थात् चतुर्णोः रामदात्तः एतदनन्तरं तत् सूत्रं वर्तते। एवं खलु कथयति, किञ्च सम्बुद्धौ इति अनडुः स इति स्थिते, एवं खलु, यतः तत्र सम्बुद्धौ अनड्वन् हे अनड्वन् इति रूपं साधनीयम्। अतः तत्र आम् नापेक्षितः, अपेक्षितः इति कृत्वा अयम् तत्र आरभ्यते सम्यक्। अतः तत्रापि कथयति, किञ्च सम्बुद्धौ हे अनडुः इति हे अनडुहस् इति स्थिते सम्बुद्धौ इति अमागमः, एवं खलु। एतेन सूत्रेण अमागमः आमः अपवादः अनुपदमेव वक्ष्यते। आमः अपवादः अमागमः भवति इति अग्रे वक्ष्यते। कथयति, तत्र सामनडुहः इति नुमपि प्राप्तः, स च सम्बुद्धौ असम्बुद्धौ च विहितत्वात् सामान्यविहितः। तदर्थं सम्बुद्धिः एव परतः अपेक्षिता इति नास्ति। कथयति, सम्बुद्धौ इत्यं तु सम्बुद्धावेव विहितत्वात् विशेषविहितः, एवं खलु। सम्बुद्धौ इति सम्बुद्धौ एव भवति, विहितत्वात् विशेषविहितः सः वर्तते। कथयति, स च निरवकाशत्वात् सामान्यविहितं नुमं बाधेत। नाम यथा असम्बुद्धौ सामान्यविहितम् आमं नुमं बाधते, आमं नुं बाधते, तद्वत् सम्बुद्धौ निरवकाशत्वात् सामान्यविहितं नुमं बाधेत। एवरीत्या बाध्यबाधकभावः अत्र उत्पद्यमानः वर्तते सम्बोधने। नुमोर्मध्ये सौ परतः नुमोर्मध्ये। कथयति, सम्बुद्धौ सौ नुं विधेश्चरिता सम्बुद्धौ सौ नुं विधेः चरितार्थत्वात् इति क्षन्तव्यः। असम्बुद्धौ सम्बुद्धौ इति न, असम्बुद्धौ न सौ सम्बुद्धेश्चरितार्थत्वात्। नाम सम्बुद्धिः अन्यत्र तत्र सम्बुद्धिभिन्नस्थले नुं विधिः अवकाशं लभते एव खलु। अमागमस्य तु अवकाशः सम्बोधने एव वर्तते खलु। अतः विशेषविहितत्वात् सोऽपि नुमं प्रबाध्य प्रवर्तेत। परन्तु नुम् इत्यत्र तु आमं विशेषविहितत्वात् नुं प्रवर्तेत, अन्यथा निर्वकाशत्वात् तस्य वैयर्थ्यं स्यात् इति भावः। कथयति, ततश्च हे अनड्वन् इति न स्यात्। नाम सम्बोधने हे अनड्वन् इति यत् साधनीयं वर्तते तन्न स्यात्। कथयति, होढः इति ढत्वे हे अनड्वट् हे अनड्वट् हे अनड्वड् इति स्यात्। यथा लिह् इत्यस्य लिट् लिड् इति साधितं, तद्वत् प्रकृते अपि ढत्वे सति हे अनड्वट् हे अनड्वड्, नाम अनड्वड् इति पुस्तकेन लिखितं, परन्तु विकल्पेन तदपि रूपं भवति, यथा विकल्पचर्त्वं तत्र भवति। अतः इति स्यात्, नाम इत्येवं रीत्या अनिष्टरूपद्वयं स्यात्, एवं खलु। इत्याशङ्क्याः, नाम इति एवं रीत्या आशङ्कां कृत्वा कथयति, समाधानं कथयति। किं कथयति,
आदित्यधिकारात् इत्यादि नुं न बाध्यते इत्यन्तं। नाम एतावत् आत् इत्यतः आरभ्य न बाधते, नुं न बाधते एतावत्पर्यन्तं समाधानं कथयति मूले पश्यन्तु। आत् इति अधिकारात् अवर्णात् परः अयं नुम्। समीचीनम्। अतः विशेषविहितेनापि नुमा आं न बाध्यते। एवं खलु। अमा च नुं न बाध्यते। पश्यन्तु, एकया युक्त्या सर्वविधाः अपि क्लेशाः निवृत्ताः। आदौ तु मूले यदुक्तम् आत् इति अधिकारात्, तर्हि अयम् आत् कुतः अनुवर्तते इति चेत् आच्छीनद्योर्नुं तत्र आत् इति पठितं, तस्य कोऽर्थः अ इति वर्णस्य पञ्चमी विभक्तेः एकवचनं तत्, अर्थात् अकारात्। नाम नुं विधानं, नुम् इति अकारादेव भविष्यति प्रकृते। असम्बुद्धौ वा सम्बुद्धौ वा उकारात् अथवा अकारभिन्नः यः वर्णः वर्तते, यथा अनडुः इत्यत्र उकारः, तस्मात् परतः अथवा ततोपि भिन्नः कश्चन स्वरः अकारभिन्नः अथवा व्यञ्जनं वा, व्यञ्जनात् तु परतः कदापि न भवति मित्, परन्तु अकारभिन्नः यः कोऽपि स्वरः अस्ति चेत् ततः परम् आगत्य प्रकृतप्रसङ्गे, अन्यत्र न, प्रकृतप्रसङ्गे नुं न भविष्यति। अकारः चेत् ततः परत एव आगत्य तत्र नुं भविष्यति। एवं खलु। अवर्णात् परो अयं नुम्, अतः विशेषविहितेनापि नुमा आं न बाध्यते। तर्हि तत्र आदौ यावत्पर्यन्तम् आकारः आं नागतः तावत्पर्यन्तं नुमे अवसरः एव नास्ति। यतः नुमः कृते तु प्रतिबन्धः कृतः आच्छीनद्योर्नुम् नुम् इत्यतः आत् इत्यस्य अनुवृत्त्या अथवा आत् इत्यस्मात् अनुवृत्तेन पदेन निर्बन्धः कृतः वा न वा। तर्हि तत्र आत् यदा तत्र भविष्यति आकारः, ततः परमेव नुं प्रवृत्तिम् अर्हति। अतः आमादौ विधेयः अन् डु आ ह अनड्वा ह, तदनन्तरम् अकारः तत्र लभ्यते, नाम दीर्घः आकारः अपि अकारेण गृह्यते तत्र तपरकरणाभावात्। नाम आत् इत्यत्र अ इत्यस्य पञ्चमी अस्ति सा, सम्यक्, न तु तपरकरणं तद् वर्तते। तप्रकरणमपि यदि भवति स्म तदापि क्लेशो नास्ति। एवं खलु। अतः आमादौ आगच्छति, तदनन्तरं नुं भविष्यति। सम्यक्। अतः विशेषविहितेनापि नुमा आं न बाध्यते। विशेषत्वेन विहितः चेदपि एतेन नुमा आं बाधितुं न शक्यते। कथयति अमा च नुं न बाध्यते। एवं किल। इदानीम् अं यः वर्तते सः नुमं प्रबाध्य प्रवर्तेत इत्यपि नास्ति। यतोहि नुमा यदि भाव्यं तर्हि अमा तत्र पूर्वं भाव्यमेव, अन्यथा नुमे अवसरः नास्ति। अतः अं भवति, अम् अकारत्वेन लभ्यते, ततः पूर्वं नुमपि भवितुमर्हति, क्लेशो नास्ति। पश्यामः अधुना व्याख्याता किं कथयति। कथयति सावनडुहः इति नुं विधौ तावत् आच्छीनद्योर्नुम् इत्यतः आत् इति पञ्चम्यन्तम् अनुवर्तते। सम्यक्। मूले पुस्तके आत् इत्यत्रापि मध्ये रेखाविन्यासः दृश्यते, सोऽपि प्रामादिकः एव, तत्र नास्ति तत् आत् इत्येव शुद्धमेव अस्ति। यदि भवतां पुस्तके नास्ति तर्हि क्लेशो नास्ति। अस्तु।
आम् कथयति आच्छिनद्योः इति आत् इति पञ्चम्यन्तम् अनुवर्तते। अतः अनडुहः अवर्णात् परः नुम् इति लाभात् इति सूत्रार्थः अत्र लब्धः भवति। पूर्वं सूत्रार्थः कथं कृतः, अस्य नुम् स्यात् सौ न। अत्र सूत्रार्थः कथं कर्तव्यः, अनडुह इत्यस्मिन् यः अकारः वर्तते तस्मात् परतः आगत्य नुम् स्थास्यति। मितिजोऽन्त्यात् परः इति तु प्रवृत्तम् एव भविष्यति। मूलशब्दः यः वर्तते अनडुह, तस्मिन् तु अपेक्षितस्थले अकारः नास्ति, नाम अन्त्य अच्त्वेन अकारः नास्ति, अन्त्याच्त्वेन तु तत्र उकारः वर्तते। अतः आमा आदौ भाव्यम्, तदेव कथयति। अतः अनडुहः अवर्णात् परः नुमिति लाभात् विशेषविहितेनापि सामनडुहः इति नुमा चतुरण्डुहो रामदात्तः इति सामान्यविहितः आम् न बाध्येत कथयति। अवर्णात् परत्वेन विधीयमानं नुं प्रति आमः उपजीव्यत्वात्। एवं खलु, नुमः आगमनाय तु अयम् आमागमः उपकारकः भवति, तस्य उपजीव्यत्वं वर्तते। तत् कारणात् एषः जीवनं प्राप्नोति। कः? आम् क्षन्तव्यं नुम् वा न वा? कथयति उपजीव्योपजीवकयोः विरोधाभावेन उपजीव्यस्य उपजीवकस्य च मध्ये कदापि विरोधः न भवति। उपजीव्यः आम्, उपजीवकः नुम्, अनयोः कदापि विरोधः न भवति। कथयति बाध्यबाधकभावविरहात्, नाम तयोः बाध्यबाधकत्वं न भवति। एवं खलु। आम्, क्वचित् अनयोः विरोधः भवति, तत्र तु ज्ञापकानि भवन्ति, कष्टाय क्रमणे इत्यादिकं यथा। कथयति प्रत्युत आमभावे नुमः प्रवृत्त्यसम्भवात्। आमेव नास्ति तर्हि नुमेव प्रवृत्तिं नार्हति तत्र, वा न वा? तथा अंसम्बुद्धौ इत्यमा च, एवं किल। तत्तेन यः अं विधीयते तेन विशेषविहितेन सावनडुहः इति नुं न बाध्यते। एवं किल, विशेषविहितत्वात् सावनडुहः इत्यनेन नुमः बाधनं न क्रियते। कुतः कथयति नुमः उपजीवकत्वेन विरोधाभावात्। नुं निमित्तं नुमः उत्पत्त्यर्थम् अस्य अमः उपजीवकत्वं वर्तते। नुमः उपजीवकत्वेन नुं यद् वर्तते तस्य उपजीवकत्वं वर्तते। सः तु अस्य आश्रयं, नाम अमम् आश्रित्य प्रवर्तते। अमः आश्रयं स्वीकृत्य तस्य प्रवृत्तिः वर्तते। अतः विरोधः एव नास्ति। कथयति प्रत्युत अमभावे नुमः प्रवृत्तिसम्भवात् इति भावः। यदि अम् एव न स्यात् तर्हि नुमपि भवितुं नार्हति। नुमः प्रवृत्तेः सर्वथा तत्र असम्भव एव भवति इति। एवं खलु। इति अयं कश्चन विशेषः, सैद्धान्तिकः विशेषः अत्र भवति। समीचीनम्। अतः एतावता किं ज्ञातम्, आमपि भविष्यति नुमपि भविष्यति, सम्बोधने अमपि भविष्यति नुमपि भविष्यति, नास्ति बाध्यबाधकभावः। एतत् सर्वमपि आच्छीनद्योर्नुम् इत्यतः आम् इत्यस्य अनुवृत्त्या अस्माभिः साधितम् इत्यपि न च विस्मर्तव्यम्। समीचीनं। ततः तत्र अग्रे कथयति आमा नुं न बाध्यते इति मूले कुत्र उक्तम्? आमा च नुं न बाध्यते इति, नाम अधः आगत्य स्थूलाक्षरैः अस्ति खलु कथयन्। तत्र किञ्चित् पाठभेदः अस्ति, तद्विषये अग्रे कथयिष्यति। अस्तु, यथाक्रमं गच्छन्तः भवामः। एवं चेत् सर्वं
सिद्धप्रायमेव, परन्तु तथापि इतः नाम अनड्वान् अनड्वन् सम्बोधने अनड्वन् इत्यनयोः उभयोः अपि तत्र विभक्तिकार्ये श्रवणात् पूर्वम् अत्र संयोगान्तलोपादिकं हल्यादिलोपः इत्यादिकं सर्वं भविष्यति। अनड्वन् इति रूपं साधयिष्यते। परन्तु ततः पूर्वम् अत्र केचन विचाराः सन्ति इतोपि कृताः, ते अपि श्रोतव्याः। तत्र उच्यते, कथयति, ननु सावनडुहः इति नुं विधौ, एवं किल, येन नुं विधानं क्रियते, आदिति अवर्ततान्नाम अथवा आदिति आवर्ततान्नाम इति वा वक्तव्यं। नाम तस्य आत् इत्यस्य अनुवृत्तिः अनुवर्तनं भवतु नाम इति भावः। आदिति अवर्तताम् इति तु न युज्यते, आवर्तताम् इति वा वक्तव्यं। यतोहि तत्र एषः आ उपसर्गः अत्र योजयितुं शक्यः। सम्यक् कथयति, तथापि आमुपजीवकत्वं नुमो न लभ्यते इति। एवं खलु, नाम आमः उपजीवकत्वम्, आम् उपजीव्यभूतः, नुम् उपजीवकभूतः। आम् द्वारा नुमः उपजीवकत्वं न लभ्यते। कथयति, अनडुहि नुमो नकारात् परत्वे अपि। आत् इति अनुवृत्तेः विरोधात्, एवं किल। अत्र पङ्क्तेः समन्वयादपि पूर्वं किञ्चित् वक्तुम् इष्यते। नाम क्वचित् पुस्तके व्याख्याता अपि तदग्रे वक्ष्यति, परन्तु अस्माकम् अथवा भवतां श्रोतॄणां भ्रमः यथा न स्यात् तदर्थं तत्र क्वचित् तत्र मूले पङ्क्तिः पठिता खलु, अमाचनुं बाध्यते इति। तत्र क्वचित् आमाचनुं न सद्यः पङ्क्तिः दृश्यमाना वर्तते, अमाचनुं न बाध्यते इति। एवमेव तत्र पाठभेदत्वेन आमाचनुं न बाध्यते इत्यपि तत्र काचित् नाम कश्चन पाठभेदः दृश्यते। तर्हि आमाचनुं न बाध्यते इति यदि वर्तते पङ्क्तिः, तर्हि तस्याः पङ्क्तेः समन्वयनं कथम् इति अग्रे अधुना उच्यमानं वर्तते। यद्यपि सिद्धान्तः अत्र सर्वोपि अवगतः वर्तते, परन्तु इतः अग्रे आमाचनुं न बाध्यते इति पाठः यः वर्तते तत्र समन्वयनं कथं कर्तव्यम् इति व्याख्याता कथयन् अस्ति। अतः यावच्छक्यं यथा सामर्थ्यम् अत्र अवगन्तुं यत्नं कुर्मः। कथयति, पुनः पठामि, ननु सावनडुः इति नुं विधौ आदिति आवर्ततां नाम तस्य अनुवर्तनं भवतु नाम। कथयति, तथापि आमुपजीवकत्वं नुमो न लभ्यते। एवं खलु, नाम नुं यः वर्तते सः आमम् आश्रित्य प्रवर्तेत इति अयं सिद्धान्तः सम्प्राप्तः न भवति। कुतः? कथयति, पूर्वपक्षः अयं वर्तते। कथयति, अनडुहि नुमो नकाराकारात् परत्वे अपि, नाम अनडुः इत्यस्मिन् शब्दे, एवं खलु, अनडुः इत्यत्र नुमः नकारात् अकारात् परत्वे अपि, नाम अनडुः इत्यस्मिन् शब्दे नकारात् परतः यः अकारः वर्तते, अनडुः इत्यत्र पश्यन्तु, प्रथमः कः वर्तते? अ वर्तते, द्वितीयः नकारः वर्तते, तदनन्तरम् अकारः वर्तते। अकारः अस्ति एव खलु अस्मिन् शब्दे, वा न वा? कथयति, नकारात् परतः यः अकारः वर्तते ततः परत्वे अपि आत् इति अनुवृत्तेः अविरोधात्, नाम अकारः एव खलु भवतः कृते अपेक्षितः, अकारात् परतः एव भवता तत्र नुं कर्तव्यः। तर्हि अनडुः इत्यस्मिन् शब्दे अकारः अस्ति एव खलु, आदौ एव अस्ति। अनडुः इत्यत्र नकारात् परतः अकारः अस्ति एव, ततः परतः आमं करोतु।
परन्तु तत्तु अनिष्टं खलु। नैव, ततः परतः आमं न नुमं करोतु, एवं किल, तत्तु अनिष्टमेव। तथा चेत् अनण्डुः इति किमपि भविष्यति वा न वा? कथयति आदित्यनुवृत्तेः अविरोधात्, नाम तत्र अपि नाम अन इत्यत्र नकारोत्तरवर्तीयः अकारः वर्तते, तस्मात् परतः अपि नुं भवितुम् अर्हति इति एतादृशव्याख्याने अपि विरोधः नास्ति खलु। आतिथि यत् अनुवृत्तिपरकं पदम् अत्र आगच्छत् वर्तते, तस्य प्रकृते सम्बन्धं संस्थाप्य तस्मात् नाम अनडुः इत्यत्र नकारात् परतः यः अकारः, तस्मात् परतः आनीय स्थापयतु एतं नुमम् इति चेत् मैवम्। एवं यदि भवान् अत्र कथयन् अस्ति तर्हि तथा न कर्तव्यम्, असिद्धान्तः न वक्तव्यः, अत्र भवता इतोपि सिद्धान्तः श्रोतव्यः। कथयति सावनडुहः इति नुं विधौ, नाम नुम् अस्ति सः मित् अपि अस्ति। कथयति मित्वात् अन्त्यात् अचः, नाम नुम् इति मित् वर्तते, अतः मिजोऽन्त्यात् परः इति उपतिष्ठते इत्युपस्थितम्, एवं खलु। तर्हि अत्र अनडुः इत्यस्मिन् शब्दे अकारः अस्ति अङ्गीकुर्मः, परन्तु किं सः अकारः अनडुः इत्यस्य शब्दस्य अन्त्यः अच् वर्तते वा इति चेत् नास्ति। कथयति अन्त्यात् अचः इत्युपस्थितं, नाम तस्य उपस्थितिः अत्र जाता। तत्र च आदित्यनुवृत्तम् अन्वेति, मिजोऽन्त्यात् परः इति सिद्धान्तं पुरस्कृत्य एव आदित्यस्य अनुवृत्तिः चिन्तनीया। तर्हि अस्य अनडुः इति शब्दस्य अन्त्यः यदि अकारः लभ्यमानः वर्तते, ततः परतः एव एतेन नुमा भाव्यं, स च अकारः आमागमादृतेन नैव लप्स्यते, यतः अन्त्यः तु अत्र उकारः वर्तते। कथयति ततश्च अनडुहीयः अन्त्यरूपः अवर्णः, अनडुः इत्यत्र नास्ति, परन्तु आमः अनन्तरं यः अवर्णः, तस्मात् परतः नुम् इति लभ्यते, नाम तस्मात् अवर्णात् परतः अयं नुमागमः भवति इति अर्थः अत्र अस्माभिः सम्प्राप्यते इति भावः। सम्यक्। तदेव अग्रे कथयति नकाराकारस्तु, अर्थात् अनडुः इत्यस्मिन् शब्दे नकारात् परतः यः वर्तते अकारः, सः तु नैवं विधः, सः एवं प्रकारकः नास्ति इति। आमुपजीवकत्वं नुमः निर्बाधमेव, अतः नुम् यः वर्तते सः आमम् उपजीव्य प्रवर्तते, आमः उपजीवकभूतः सः वर्तते इति कृत्वा आम् अत्र नाम आम् अत्र आदौ प्रवर्तते एव, तस्य बाधो न भवति। नुमः नाम नुमपि अत्र प्रवर्तते एव। कथयति एवं सम्बुद्धौ अमुपजीवकत्वं ज्ञेयं, नाम सम्बुद्धौ अमः उपजीवकत्वम् अस्य नुमः भवति, तत्रापि एवं रीत्या एव ज्ञेयं, साक्षात् एवमेव तत्रापि विचारः अस्ति। कथयति क्वचित् पुस्तके आमानुं न बाध्यते इति पठ्यते। आम् यः वर्तते तेन नुं न बाध्यते, मूले तत्र अमानुं न अमा च नुं न बाध्यते इति खलु उच्यमानं वर्तते, परन्तु क्वचित् आमानुं न बाध्यते इति पठ्यते। कथयति तत्र इयं योजना, तत्र एवं रीत्या व्याख्यानं क्रियते। अतः आम् नुमं प्रबाध्य एव प्रवर्तेत इत्यपि नास्ति इति भावः। उभयोः कश्चन सम्बन्धः आश्रयश्च वर्तते, एवं खलु इति कश्चन पाठभेदपरकः विचारः व्याख्यात्रा अत्र उक्तः। उभयविधपाठे लब्धे अपि समन्वयनं कर्तुं शक्यते इति युक्त्या तत्र व्याख्यात्रा प्रतिपादनं कृतम् इत्यर्थः।
अस्तु, किम् अग्रे कथयन्नस्ति तत् पश्यामः। कथयति, ननु बफ्फनड्वाङ् हि कुलानि, तत्र बहवः तत्र अनड्वाहः वर्तन्ते यस्मिन् कुले अथवा वर्तन्ते यस्य कुलस्य, तत् कुलं बफ्फनड्वाङ् हि कुलं, नैव तानि कुलानि बहुत्वेन खलु विवक्षितं, तर्हि विग्रहः कर्तव्यः। बहवः अनड्वाहः वर्तन्ते येषु कुलेषु तानि कुलानि बफ्फनड्वाङ् हि कुलानि, एवं खलु कथयति। इत्यत्र नपुंसकस्य झलचः इति नुमपेक्षया परत्वात् आम् स्यात्। एवं किल, नाम प्रकृते स्थितिः का भवति, बफ्फनड्वाः, तत्र यदा समासं प्रविशामः लौकिकविग्रहः भवति, अलौकिकविग्रहः भवति, समासः भवति, सुब्लुक् भवति, तदनन्तरं बहु अनडुः इति अवशिष्यते, एवं किल। यतः मूलशब्दस्तु अनडुः, यश्च उपपदसमासमाश्रित्य अनः वहति इत्यस्मिन् अर्थे तत्र क्विपि डत्वादिविधानेन च लब्धः, सम्प्रसारणादिकं च विधाय। तर्हि बहु अनडुः बफ्फनडुः तत्र कथयन्नस्ति। बफ्फनड्वाहि इति तदेव अजराणि अजरांसि इति यथा रूपाणि साधितानि अस्माभिः तद्वद् इदमपि रूपं चिन्तयन्तु। यतोहि तत्र अजन्तनपुंसकलिङ्गप्रकरणे सा व्यवस्था बहुद्भिः पठिता वर्तते, अतः बफ्फनड्वाङ् हि इत्यस्य रूपस्य सिद्ध्यर्थं क्लेशः एव न स्यात्। नुमि सति उपदः दीर्घादिकं भवति, अन्यानि कार्याणि तत्र जस् परतः भवति, तस्य शस् इति विधानं भवति, नैव तस्य शि इति विधानं भवति इति इमानि कार्याणि सर्वाणि अपि अस्माभिः पठितानि वर्तन्ते। तत्र कथयन्नस्ति नपुंसकस्य झलचः, नाम तत्र झलाश्रितः झलन्ताश्रितः नुं भवति तत्र, एवं खलु। बफ्फनड्वः बफ्फनड्वाः नुं, तदेव आमागमानन्तरं तत्र बफ्फनड्वाः इति शब्दः भवति, आम् सहितः शब्दः बफ्फनड्वाः इति भवति। सम्यक्, ततः परतः जस् भवति, तस्य शि इति आगतं भवति, शि इत्यस्य इ भवति, तदनन्तरं नपुंसकस्य झलचः इत्यस्य प्रवृत्तिः भवति, एवं खलु। तर्हि बफ्फनड्वा न ह इ इति खलु स्थितिः जायते, नकारस्य अनुस्वारः भवति, बफ्फनड्वाङ् हि इति रूपं सिद्धं भवति। तत्र कथयति नपुंसकस्य झलचः इति नुमपेक्षया परत्वात् आम् स्यात्, एवं खलु। यतः आमः अपि प्राक्तनस्थितिः तत्र बफ्फनडुः इत्येव वर्तते, आमागमस्तु पश्चात् भवति। बफ्फनडुः यतः सुप्रत्ययः परतः अपेक्षितः भवति, अथवा सर्वनामस्थानसंज्ञकः प्रत्ययः परतः अपेक्षितः भवति, तदा एव आम् भवति। अस्मै अपि सर्वनामस्थानसंज्ञकः परतः अपेक्षितः, नपुंसकस्य झलचः इत्यस्य कृते अपि सर्वनामस्थानसंज्ञकः प्रत्ययः परतः अपेक्षितः। कथयति परत्वात् आम् स्यात्, नाम नपुंसकस्य झलचः इति प्राक्तनं शास्त्रम्, आम् विधायकं तु परशास्त्रम्, अतः परत्वात् आम् स्यात्। कथयति कृते त्वामि पुनर्नुं न भवति, आम् यदि कृतः पुनः तर्हि तत्र नुं न भवति, कुतः, विप्रतिषेधेन यद्बाधितं तद्बाधितमेव इति न्यायात् इत्यतः आह। नाम विप्रतिषेधे सति, नाम तुल्यबलविरोधे सति यस्य बाधः कृतः एकवारं तस्य बाधः कृतः, तर्हि आम् इति यदि प्रवृत्तः तर्हि नुं न स्यात्, नुं यदि न स्यात् तर्हि बफ्फनड्वाङ् इति रूपं न स्यात्, बफ्फनड्वाहि इत्येव रूपं स्यात्, तत्तु अनिष्टम्।
अतः किम् अत्र समाधानं तदग्रे वक्ष्यते, तदग्रिमे पाठे वयं पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। एवञ्च हलन्तपुंलिङ्गप्रकरणस्यास्य षष्ठः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।